द्वितीय स्कन्धः अथ द्वितीयोऽध्यायः सेकेंड चैप्टर फ्रॉम श्लोका 1 श्रीशुक उवाच श्रीशुक उवाच श्रीशुक उवाच इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयाम् इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयाम् इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयाम् प्रतिवक्तुं न च उत्सेह औत्कण्ठ्यात् स्मारितेश्वरः प्रतिवक्तुं न च उत्सेगः औत्कण्ठ्यात् स्मारितेश्वरः प्रतिवक्तुं न च उत्सेह औत्कण्ठ्यात् स्मारितेश्वरः श्रीशुक उवाच इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयाम् प्रतिवक्तुं न च उत्सेह औत्कण्ठ्यात् स्मारितेश्वरः यः पञ्चहायनो मात्रा प्रातराशाय याचितः तन्नैष रचयन्यस्य सपर्यां बाललीलया कथं सेवया तस्य कालेन जरसङ्गतः सकदं सेवया तस्य कालेन जरसङ्गतः सकदं सेवया तस्य कालेन जरसङ्गतः पृष्टो वार्तां प्रतिब्रूयात् भर्तुः पादौ अनुस्मरन् पृष्टो वार्तां प्रतिब्रूयात् भर्तृपादावनुस्मरन् पृष्टो वार्तां प्रतिब्रूयात् भर्तुः सकदं सेवया तस्य कालेन जरसङ्गतः पृष्टो वार्तां प्रतिब्रूयात् भर्तृपादावनुस्मरन् समुहूर्तम् अभूत् तूष्णीं कृष्णाग्रिसुधया वृषम् तीव्रेण भक्तियोगेन निमग्नः साधु निर्वृतः पुलकोद्भिन्न सर्वाङ्गः मुञ्चन्मीलदृशा शुचः पुलकोत्पिन्न सर्वाङ्गः मुञ्चन्मीलदृशा शुचः पुलङ्गोत्पिन्न सर्वाङ्गः मुञ्चन्मीलदृशा शुचः पूर्णार्थो लक्षितस्तेन स्नेहः प्रसर सम्प्लुतः पूर्णार्थो लक्षितस्तेन स्नेहप्रसर संप्लुतः पूर्णार्थो लक्षितस्तेन स्नेहप्रसर संप्लुतः पुलकोत्पिन्न सर्वाङ्गः मुञ्चन्मीलदृशा शुचः पूर्णार्थो लक्षितस्तेन स्नेहप्रसर संप्लुतः शनकैर्भगवल्लोकात् नृलोकं पुनरागतः
विदुरम् प्रत्याह उद्धव उत्स्मयन् उद्धव उवाच उद्धव उवाच कृष्णद्युमनि निम्लोचे कीर्णेष्वजगरे नः कृष्णद्युमनि निम्लोचे कीर्णे स्वजगरे नः कृष्णद्युमनि निम्लोचे कीर्णे स्वजगरे नः किं नु न कुशलं ब्रूयाम् गतश्रीषु गृहेष्वहम् किं नु न कुशलं ब्रूयाम् गतश्रीषु गृहेष्वहम् किं नु न कुशलं ब्रूयाम् गतश्रीषु गृहेष्वहम् उद्धव उवाच कृष्णद्युमनि निम्लोचे कीर्णेष्वजगरे नः किं नु न कुशलं ब्रूयाम् गतश्रीषु गृहेष्वहम् दुर्भगो बत लोकोऽयं यदवो नितरामपि ये संवसन्तो न विदुः हरिं वीणायिवोडुपम् इंगितज्ञाः पुरुः प्रौढा एकारामाश्च सात्वताः इंगितज्ञा पुरुप्रौढा एकारामाश्च सात्वताः इंगितज्ञा पुरुप्रौढा एकारामाश्च सात्वताः सात्वतां वृषभं सर्वे भूतावास समं सत सात्वता वृषभं सर्वे भूतावासम संसदः मंसदः भूतावासम् अमं सत भूतावासम् अमं सदा सात्वता वृषभं सर्वे भूतावासम् अमं सदा इंगितज्ञा पुरुप्रौढा एकारामाश्च सात्वताः सात्वता वृषभं सर्वे भूतावासम् अमं सदा देवस्य मायया स्पृष्टा ये चान्यत् असदाश्रिताः ये चान्यत् असदाश्रिताः राम्यते धीर्न तद्वाक्यैः आत्मन्युक्तात्मनो हरौ राम्यते धीर्न तद्वाक्यैः आत्मन्युक्तात्मनो हरौ
प्रदर्श्यत तप्त तपसा अवितृप्त दृशां नृणाम् प्रदर्श्य तप्त तपसाम् अवितृप्तदृशां नृणाम् प्रदर्श्य तप्त तपसाम् अवितृप्तदृशां नृणाम् आदायान्तरधाद्यस्तु स्वबिम्बं लोकलोचनम् आदायान्तरदात्यस्तु स्वबिम्बं लोकलोचनो आदायान्तरदात्यस्तु स्वबिम्बं लोकलोचनो प्रदर्श्य तप्त तपसाम् अवितृप्तदृशां नृणाम् आदायान्तरदात्यस्तु स्वबिम्बं लोकलोचनो यन्मर्त्यलीलौपैकं स्वयोगमाया बलं दर्शयता गृहीतम् विस्मापनं स्वच्छ च सौभगर्देः परं पदं भूषणभूषणाङ्गम् यद्धर्मसूनोर्बत राजसूये यद्धर्मसूनोर्बदराजसूये निरीक्ष्य दृक्स्वस्त्ययनं त्रिलोकः निरीक्ष्य दृक्स्वस्य यनं त्रिलोकः निरीक्ष्य दृक्स्वस्य यनं त्रिलोकः कार्ष्येण चाद्येह गतं विधातुः कार्च्येन चात्येन गदं विधातुः कार्च्येन चात्येन गदं विधातुः अर्वाक्षितौ कौशलमित्यमन्यत अर्वाक्षुदौ कौशलमित्यमन्यत अर्वाक्षुदौ कौशलमित्यमन्यत यद्धर्मसूनोर्बदराजसूये निरीशदृक्स्वस्य यनं त्रिलोकः कार्श्येन चात्येन गदं विधातुः अर्वाक्षुदौ कौशलमित्यमन्यत यस्यानुरागप्लुतः सरासलीलावलोकः प्रतिलब्धमानाः व्रजस्त्रियो दृग्भिरनुप्रवृत्तधियो वतस्तुः किल कृत्यशेषाः प्रजस्त्रियो दृग्भिरनुप्रवृत्तधियो वतस्तुः किल कृत्यशेषाः प्रशान्तरूपेष्वितिरैः स्वरूपैः प्रशान्तरूपेष्वितरैः स्वरूपैः
स्वशान्तरूपेष्वितरैः स्वरूपैः अभ्यर्ध्यमानेषु अनुकम्पितात्मा अभ्यर्थमानेषु अनुकम्पितात्मा अभ्यर्थमानेषु अनुकम्पितात्मा अभ्यर्ध्यमानेषु अनुकम्पितात्मा अभ्यर्थ्यमानेषु अनुकम्पितात्मा अभ्यर्थ्यमानेषु अनुकम्पितात्मा परावरेषु महदंशयुक्तः परावरेशो मगदंशयुक्तः परावरेशो मगदंशयुक्तः अजोऽपि जातो भगवान् यथाग्निः अजोऽपि जातो भगवान् यदाक्तिः अजोऽपि जातो भगवान् यदाक्तिः स्वशान्तरूपेष्वितरैः स्वरूपैः अभ्यर्थमानेषु अनुकम्पितात्मा परावरेशो युक्तः अजोऽपि जातो भगवान् यदाक्तिः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविंद गोविंद प्रेमिके सद्गुरु महाराज की जय।